ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभ्रुविजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य समासस्वरप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे षड्विंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ वयं सूत्रं पठितवन्तः। स्फिगपूतवीणाञ्जोद्भकुक्षीसीरनाम नाम च अपात् इमान्यन्तोदात्तानि इति। अप इत्येतस्मात् परतः स्फिगादयः एते शब्दाः यदि भवन्ति तर्हि एतेषाम् अन्तोदात्तत्वं भवति इति सूत्रस्य अर्थः। सम्यक्। अपस्फिगम्, अपपूतम्, अपवीणम्, अपाञ्जः, अपाध्वा इमानि उदाहरणानि दृष्टानि। अत्र स्वरव्यवस्था उत्तरपदान्तोदात्ततया दृष्टा। ततः उपसर्गादध्वनः इत्यस्य अभावे इदम्। एतदेव च ज्ञापकं समासान्तानित्यत्वे, समासान्तानाम् अनित्यत्वे। सीरनाम, अपसीरम्, अपहलम्। नाम नामन् इति शब्दे परतः तु अपनाम इति पठितं। ततः स्फीगपूतकुक्षिग्रहणबहुव्रीह्यर्थं, ग्रहणम् अबहुव्रीह्यर्थम्, अध्रुवार्थम्, अस्वाङ्गार्थं च इति तत्रोक्तम्। ततः अधेरुपरिस्थम् इति सूत्रं पठितम्। सूत्रस्य अर्थः दृष्टः। यत् अधेः उत्तरम् उपरिस्थवाचि अन्तोदात्तं स्यात्। एवं खलु। अध्यारूढो दन्तः अधिदन्तः, दन्तस्योपरि जातः दन्तः, उपरिस्थं किम् अधिकरणं। ततः सूत्रं पठितम्। अनोरप्रधानकनीयसी, अनोः परम् अप्रधानवाची कनीयश्चान्तोदात्तम्। अनुगतः ज्येष्ठः, अनुज्येष्ठः, पूर्वपदार्थप्रधानः प्रादिसमासः, अनुगतः कनीयान्, अनुकनीयान्, उत्तरपदार्थप्रधानः। प्रधानार्थं च कनीयो ग्रहणम्। अप्रेति किम् अनुगतो ज्येष्ठः, अनुज्येष्ठः। ततः पुरुषश्चान्वादिष्टः इति अग्रिमं सूत्रं पठितम्। अनोः परोन्वादिष्टवाची पुरुषोऽन्तोदात्तः भवति इति सूत्रस्य अर्थः दृष्टः। ततः अन्वादिष्टः पुरुषः, अनुपुरुषः। अन्वादिष्टः किम् अनुगतः पुरुषः, अनुपुरुषः। ततः अतेरकृत्पदे इति अग्रिमं सूत्रं पठितम्। अतेः परम् अकृदन्तं परशब्दश्चान्तोदात्तः, पदशब्दश्चान्तोदात्तः अत्यङ्कुशो नागः। प्रतिपदा गायत्री इति उदाहरणद्वयं दृष्टं। ततः अकृत्पदे किम् अधिकारः। अतेर्धातुलोप इति वाच्यम्। इह माभूत् शोभनो गार्ग्यः अधिगार्ग्यः। इह च स्यात् अतिक्रान्तः कारुमति कारुकः। सम्यक्। ततः नेरनिधाने इति अग्रिमं सूत्रं पठितम्। निशब्दात् उत्तरपदम् अन्तोदात्तं स्यात् अनिधानार्थे नि इति शब्दः ज्ञायते खलु। ततः निमूलं न्यक्षम्
इति उदाहरणद्वयं पठितं। ततः अनिधाने किं निहितः दण्डः निदण्डः प्रतेरनुष्वादयस्तत्पुरुषे इति अग्रिमं सूत्रं पठितं। प्रतेः परे अनुष्वादयः अन्तोदात्ताः इत्युक्तम्। ततः प्रतिगतः अंशुः प्रत्यंशुः प्रतिजनः प्रतिराजा इति। ततः समासान्तस्य अनित्यत्वान् न टच् प्रतिराजा इत्यत्र इति भावः। ततः सूत्रं पठितम् उपाद्यजजिनमगौरादयः इति। उपात्परं यत् द्व्यच्कम् अजिनञ्च अन्तोदात्तं तत्पुरुषे गौरादीन् वर्जयित्वा उपदेवः उपेन्द्रः उपाजिनम् इमानि उदाहरणानि दृष्टानि। ततः अगौरादयः किम् उपगौरः उपतैषः तत्पुरुषे किम् उपगतः सोमः अस्य इति उपसोमः सौरभक्षेपणे इति अग्रिमं सूत्रं पठितम्। अस्य सूत्रस्य अर्थः दृष्टः सोः उत्तरपदं निन्दायामन्तोदात्तं स्यात् तत्पुरुषे इति। ततः सुरत्रपूजायामेव वाक्यार्थस्तत्र निन्दा असूयया तथा अभिधानात् सोः किं कुब्राह्मणः अवक्षेपणे किं सुवृषणम् इति प्रत्युदाहरणद्वयमपि पठितं। ततः विवहाषोत्पुच्छे इति अग्रिमं सूत्रं पठितं। तत्र उच्छशब्दात् परः पुच्छशब्दः अन्तोदात्तो वा स्यात् तत्पुरुषे इति सूत्रस्य अर्थः दृष्टः। उत्क्रान्तः पुच्छादुत्पुच्छः यदा तु पुच्छम् उदस्यति उत्पुच्छयते एरच् उत्पुच्छस्तदा थाथादिस्वरेण नित्यम् अन्तोदात्तत्वे प्राप्ते विकल्पोऽयं सेयम् उभयत्र विभाषा तत्पुरुषे किम् उदस्तं पुच्छन् येन सः उत्पुच्छः इति। इमानि सूत्राणि गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। असूययेति यस्त्वनर्थे उपस्थिते सुखायमानः आस्ते तं प्रत्येवम् उक्ते क्षेपो गम्यते। ततः विभाषोत् उच्छशब्दात् परः पुच्छशब्दः अन्तोदात्तो वा स्यात् तत्पुरुषे सेयमुभयत्र विभाषेति। आद्यायां व्युत्पत्तौ अव्ययपूर्वपदप्रकृतिस्वरेण बाधितत्वात् समासस्य अन्तोदात्तत्वम् अप्राप्तं। द्वितीयायां तु व्युत्पत्तौ थाथादिस्वरेण नित्यम् अन्तोदात्तत्वं प्राप्तमिति कृत्वा उभयत्र विभाषा इति अस्ति। समीचीनम् इति। एतावत् पर्यन्तः प्रकृते अस्ति कश्चन विशेषः यः अस्माभिः पठितः गते पाठे। अयम् अस्माकं क्रमे समासस्वरप्रकरणस्य षड्विंशः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे समासस्वरप्रकरणस्य सप्तविंशः पाठः आरब्धः भवति। तत्र अग्रिमं सूत्रमधुना पठनीयं। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। द्वित्रिभ्यां मूले पश्यामश्चेत् द्वित्रिभ्यां पादन्मूर्धसु बहुव्रीहौ इति अस्ति सूत्रम्। सूत्रस्य पदच्छेदः द्रष्टव्यः। तत्र द्वित्रिभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति। ततः पादन्मूर्धसु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। बहुव्रीहौ इति अपि सप्तमी विभक्तेः एव पदं भवति, परन्तु एकवचने भवति। विभाषोत्पुच्छे इत्यतः विभाषा इत्यनुवर्तते। उत्तरपदादिः इत्यतः उत्तरपदस्य इति लभ्यते। ततः अन्तः इति अधिकारः तु अत्र सम्बध्यते एव। आदिरुदात्तः इत्यतः उदात्तः इति च अत्र लभ्यते। सूत्रार्थः द्रष्टव्यः। ततः पूर्वं विग्रहमपि पश्यामः। द्विश्च त्रिश्च द्वित्री ताभ्यां द्वित्रिभ्यां
इतरेतरयोगद्वन्द्वः भवति। ततः पादश्च दन्ताश्च मूर्धा च, तत्र पाद् च इति वक्तव्यम्, एवं खलु। पाद् च दन्ताश्च मूर्धा च, पादन्मूर्धानः तेषु पादन्मूर्धसु। व्याख्याता कथयति पादिति कृताकारलोपो गृह्यते, एवं खलु। नाम यस्य पाद इति शब्दस्य लोपः कृतः भवति तादृशः पाद इति अत्र गृह्यते। ददिति कृतददादेशो दन्तशब्दः, पादन्, दन्त इति नास्ति, तर्हि विग्रहे इतोपि परिष्कारः कर्तव्यः। पाद् च दत् च मूर्धा च, एवं। दत् इति कृतददादेशः दन्तशब्दः, पद्दन्नो मास् इत्यादिना भवति खलु, ददादेशः इति, तद्विषये इदमुच्यते। आभ्याम् इति मूले पश्यन्तु। आभ्यां परेषु अन्तो दात्तो वा, व्याख्याता कथयति द्वित्रिभ्याम्, आभ्यां परेष्वेषु, परेष्वेष्वन्तो दात्तो वा स्यात्। तर्हि परेषु एषु, एषु केषु इति चेत् पादन्मूर्धसु, अतः एते परतः अपेक्षितः। पाद् इति वा दत्तु इति वा मूर्धन् इति वा परतः अपेक्षितः भवति शब्दः। सम्यक् इति अस्ति अत्र विषयः। तर्हि एषः विषयः स्पष्टः भवति। पूर्वपदत्वेन द्वि अथवा त्रि इति पदम् इति सत्यम् इति पदम्, उत्तरपदत्वेन पाद् दत् अथवा मूर्धन् इति वा स्यात्। सम्यक् उदाह्रियते। तत्र द्विपात् चतुष्पाच्च रथाय, द्विपाद् इति साध्यते। द्वौ पादौ यस्य, द्विपात् संख्यासु पूर्वस्य इति पादस्य अकारलोपः, संख्यासु पूर्वस्य तेन पादस्य आकारस्य लोपः भवति। अतः द्विपाद् इत्यत्र प्रकृतसूत्रेण उत्तरपदान्तोदात्तता भवति। अतः तत्र पकारात् परतः आकारः यः सः उदात्तः भवति, अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः च अत्र भवति। समीचीनं। ततः त्रिपादूर्ध्वः इति अग्रिमम्। अत्रापि त्रि इति पूर्वपदं, पाद् इति उत्तरपदं, पूर्वदेव द्वित्रिभ्यां पादन्मूर्धसु बहुव्रीहौ इत्यनेन उत्तरपदान्तोदात्तता अवगन्तव्या, एवं खलु। दत्त परतः उदाहरति, द्विदन् इति, एवं खलु। तत्र वयसि दन्तस्य दतृ, अपि च अत्र तदेव मया पद्दन्नो मास् इत्युक्तं खलु, सः नायमादेशः, एवं खलु। अतः तत्र किञ्चित् जागरूकैः भाव्यं। वयसि दन्तस्य दतृ इत्यनेन दतृ इति रिदिदन्तः अयं धातुः आदेशः भवति दतृ इति, अतः एव तत्र नुमा नकारः लभ्यते, द्विदन् इति। अत्रापि द्वि इति पूर्वपदम् अस्ति एव इति कृत्वा ततः परतः दन्त इत्यस्य स्थाने यः दन् इति आदेशः जातः वर्तते, दत् इति वस्तुतः आदेशः जातः भवति, विभक्तिकार्ये कृते सति द्विदन् इति लभ्यते। तत्र दकारात् परतः यः अकारः तस्य उदात्तता भवति, अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः च अत्र भवति। सम्यक् इति कश्चन विशेषः। मूर्धन् इति शब्दस्य उदाहरणमग्रे अस्ति। किं? त्रिमूर्धानं सप्तरश्मिम् इत्यस्ति। तर्हि त्रिशब्दात् परतः मूर्धन् इति शब्दः अस्ति एव। अतः प्रकृतसूत्रेण त्रिमूर्धानम् इत्यत्र द्वित्रिभ्यां पादन्मूर्धसु बहुव्रीहौ इत्यनेन अन्तोदात्तता भवति। अतः अन्त्यः अच उदात्तः भवति, ततः अनुदात्तं पदमेकवर्जम् इत्यनेन शेषनिघातः भवति।
सम्यक् इत्यस्ति। अत्र कश्चन विचारः उच्यते, व्याख्याता इङ्गितं करोति। मूर्धन्यकृतसमासान्त एव मूर्धन् शब्दः इति मूले पश्यन्तु। मूर्धन् इति समासान्तः एव मूर्धशब्दः। प्रकृते उदाहरणे तद् बहुव्रीहिः खलु अपेक्षितः। बहुव्रीहौ इति साक्षादेव उक्तमस्ति। सर्वत्रापि द्वौ पादौ यस्य, त्रयः पादाः यस्य, द्वौ दन्तौ यस्य, त्रयः मूर्धानः यस्य, तर्हि प्रकृते किमुच्यते नाम मूर्धन् इत्यत्र मूर्धन् इति अकृतसमासान्तः एव मूर्धशब्दः। नाम अत्र समासान्तः न कृतः वर्तते उदाहरणे, अन्यथा त्रिमूर्धः इति किमपि स्यात्, एवं खलु। वस्तुतः अकृतसमासान्तः नाम सूत्रे अकृतसमासान्तत्वेन पठितः इति भावः, एवं खलु। द्वित्रिभ्यां पादन्मूर्धसु, अन्यथा यदि समासान्तता स्यात् तर्हि द्वित्रिभ्यां पादन्मूर्धेषु इति स्यात् समासान्ते प्रत्यये सति, एवं खलु। कश्चन अच् वा अन् वा कोऽपि समासान्तः प्रत्ययः अथवा अन्यः प्रत्ययः वा बहुव्रीह्याश्रयणात् कप् वा प्रत्ययः समासान्तः कोऽपि भवति स्म, परन्तु सः न कृतः मूले सूत्रे अपि। तद्विषये तत्र कथयन्नस्ति। मूर्धन् इति अकृतसमासान्तः एव मूर्धशब्दः। तस्य अग्रे कथयति तस्यैतत्। व्याख्याता अपि किं पश्यन्नस्ति पश्यामः। एतच्च मूर्धस्विति निर्देशादेव अवसीयते, अन्यथा मूर्धेष्विति निर्देश्यन् स्यात्। आमां स एव विषयः। किमर्थं पुनः अकृतसमासान्तः एव निर्दिष्टः इत्यतः आह तस्येति मूल्य द्रष्टव्यम्। तस्य एतत् प्रयोजनम् असत्यपि समासान्ते अन्तोदात्तत्वं यथा स्यात्। नाम असत्यपि समासान्ते यदि समासान्तः नास्ति तदापि अन्तोदात्तत्वं यथा स्यात्, तदर्थमेव निर्दिष्टं वर्तते इति भावः। अतः समासान्तः त्रिमूर्धानम् इत्यत्र तु नास्ति एव खलु। यदि भवति स्म तर्हि तु द्वितीया विभक्तेः एकवचने त्रिमूर्धम् इति भवति स्म। व्याख्याता अत्र किं वदति, यदि अकृतसमासान्तस्य उपादानं तर्हि यदा समासान्तः क्रियते तदा न प्राप्नोति, एवं खलु। नाम अकृतसमासान्तस्य उपादानं नाम ग्रहणं कृतं वर्तते सूत्रे मूर्धसु इत्युक्त्वा, तर्हि यदा समासान्तः क्रियते तदा न प्राप्नोति। समासान्तप्रत्ययः यदि क्रियते तदा न प्राप्नोति, तदा समासान्तत्वेन पाठः नास्ति सूत्रे मूर्धन् शब्दस्य। तस्य शब्दान्तरत्वात् इत्यतः आह यदापि इति मूले पश्यन्तु। तत्र यदापि इति नास्ति खलु, यद्यपि इति अस्ति। यद्यपि च समासान्तः क्रियते तथापि बहुव्रीहिकार्यत्वात् तदेकदेशत्वाच्च समासान्तोदात्तत्वं पक्षे भवत्येव, एवं खलु। विषयः स्पष्टः एव खलु न। पश्यन्तु, यद्यपि समासान्तः क्रियते, यथा समासान्तविधानम् अत्र विकल्पेन भवितुमर्हति खलु, अथवा अनित्यतया तस्य प्रवृत्तिः अप्रवृत्तिः उभयथापि भवितुमर्हति खलु, तथापि बहुव्रीहिकार्यत्वात् तदेकदेशत्वाच्च, नाम प्रकृते बहुव्रीहिसम्बद्धं कार्यं खलु क्रियते, बहुव्रीहिः अपेक्षितः इति अस्ति। कार्यत्वात् तदेकदेशत्वाच्च, तर्हि बहुव्रीहेः एकदेशभूतः मूर्धन् शब्दः भवत्येव खलु, समासान्तो वा असमासान्तो वा। समासान्तोदात्तत्वं पक्षे भवत्येव। तर्हि पक्षे समासान्तोदात्तत्वं समासान्ते प्रत्यये कृते सत्यपि भवत्येव इति भावः। समीचीनम्। अतः समासान्तस्य अपि उदाहरणं प्रदत्तवान्, द्विमूर्धः त्रिमूर्धः इति। व्याख्याता किं कथयति पश्यामः।
इह हि यदापि यद्यपि मूले यद्यपि इति अस्ति इह हि बहुव्रीहिः कार्यत्वेन उपात्तः न मूर्धन् शब्दः तदेकदेशत्वाच्चेति तस्य बहुव्रीहेः एकदेशः समासान्तस्य भावः तस्य बहुव्रीहेः एकदेशः समासान्तः तस्य भावः तत्त्वं नाम तद्वत्त्वं तत्त्वमित्येव वक्तव्यं तस्मादिति स एव अर्थः तदेकदेशित्वादिति पाठे तु बहुव्रीहेः एकदेशी अवयवी यस्य सः तदेकदेशी समासान्तः तद्भावः तत्त्वं तस्मात् इति स एव अर्थः तदेवं बहुव्रीहेः कार्यत्वात् तदेकदेशत्वात् च समासान्तस्येति यदा समासान्तः क्रियते तदाप्ययं विधिर्भवत्येव इति भावः नाम उभयथापि भवति तर्हि सूत्रे समासान्तत्वेन निर्देशः असमासान्तत्वेन निर्देशः कथञ्चित् वा निर्देशः कृतः वर्तते अथवा असमासान्तत्वेन वर्तमाने यदि निर्देशः कृतः वर्तते तर्हि असमासान्ते परतः अपि मूर्धन् शब्दस्य बहुव्रीहौ तत्र अन्तोदात्तता भवत्येव इति भावः सम्यक् द्विमूर्ध त्रिमूर्ध द्विमूर्ध इत्यत्र कथयति द्वित्रिमूर्धाभ्यां शमूर्ध्नः इति शः समासान्तः अयमस्ति सः प्रत्ययः कः शप् प्रत्ययः अ इति अवशिष्यते टेर् लोपः भवति अन् इति गच्छति उभयत्रापि द्विमूर्धन् त्रिमूर्धन् तत् अन्तोदात्तता भवति ततः अनुदात्तं पदमेकवर्जम् इत्यनेन तत्र शेषनिघातः जायते समीचीनम् अग्रे कल्याणमूर्धेति मूले प्रत्युदाहरणमुक्तं खलु द्वित्रिभ्यां किं कल्याणमूर्धा इति द्वि अथवा त्रि एतस्मात् शब्दात् परतः तत्र कल्याणं मूर्धा यस्य इत्येवं विग्रहं कृत्वा तत्र नाम द्वि अथवा त्रि एतस्मात् परतः मूर्धन् इति शब्दः नास्ति इति कृत्वा उत्तरपदान्तोदात्तता अत्र न भवति परन्तु पूर्वपदप्रकृतिस्वरः एव अत्र भवति तदेव कथ्यते पूर्वपदप्रकृतिस्वरः एव भवति कल्याणशब्दः लगावन्ते द्वयोश्च भवशो गुरुः इति सूत्रं पठितं खलु फिट्सूत्रम् इत्यादिना मध्योदात्ताः इति कथयति अग्रे कथयति बहुव्रीहौ किं द्वयोर्मूर्धा द्विमूर्धा इत्यस्ति एवं खलु अत्र तु बहुव्रीहिः नास्ति न वा अत्र तु तत्पुरुषः षष्ठी तत्पुरुषसमासः वर्तते अतः प्रकृते समासान्तोदात्तता न भवति परन्तु तत्पुरुषे तुल्यार्थ इत्यादि व्यवस्था अत्र द्रष्टव्या समीचीनम् अथवा तस्यापि प्राप्तिः नास्ति तर्हि तस्य स्यादेव यथा अन्यथा समासस्य इत्युक्ते सति पुनरपि अन्तोदात्ततैव स्यात् तथा चेत् प्रत्युदाहरणस्य अस्य तथा दृढप्रयोजनं न स्यात् भवतु नाम इति एतावान् विशेषः अस्मिन् सूत्रे भवति व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति कथयति सक्थञ्च मूले पश्यामश्चेत् सक्थञ्चाक्रान्तात् इत्यस्ति सक्थम् इति प्रथमाविभक्तेः एकवचनान्तं भवति च इति अव्ययपदं भवति आक्रान्तात् इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति तत्र अक्रान्तात् इति खलु आक्रान्तात् इत्येव अस्ति अस्तु अस्तु विभाषोत्पुच्छे एवं खलु सूत्रं पूर्वं पठितं तस्मात् विभाषा इत्यनुवर्तते किञ्च सद्यः एव तत्र सूत्रं यद् पठितं द्वित्रिभ्यां पादन्मूर्धसु बहुव्रीहौ इत्यतः बहुव्रीहौ इत्यनुवर्तते उत्तरपदादिः इत्यतः उत्तरपदस्य इत्यनुवर्तते ततः अन्तः इति अधिकारः अस्ति एव आदिरुदात्तः इत्यतः उदात्तः इति च अनुवर्तते सूत्रार्थः द्रष्टव्यः मूले स्पष्टत्वान्नोक्तः व्याख्याता कथयति बहुव्रीहौ सक्थिक्षणोः स्वाङ्गात् षच् इति षजन्तः सक्थशब्दः अत्र अवगन्तव्यः सूत्रे
उत्तरपदम् अन्तोदात्तं वा स्यात् स चेत् क्रशब्दान्तात् परः न भवति इति कथयति। तथा चेत् तर्हि तु क्र अन्ते यस्य सः क्रान्तः न क्रान्तः अक्रान्तः इत्येवं विग्रहः अत्र द्रष्टव्यः। आक्रान्तात् इति न अक्रान्तात् इति एवं विग्रहः द्रष्टव्यः। अक्रान्तात् इति तृतीयस्य पदस्य सम्यक् एवं खलु। सः सक्थशब्दः क्रशब्दात् परः न भवति यदा तदा एषा व्यवस्था का अन्तोदात्तव्यवस्था। सक्थ इति शब्दः षजन्तः तु उत्तरपदत्वेन अपेक्षित एव। सम्यक् कथयति। चित्वान् नित्यमन्तोदात्तत्वे प्राप्ते अयं विकल्पः। किं तत् सूत्रं? चितः इत्यनेन। तर्हि विकल्पो विधीयते। गतसूत्रस्यापि यानि उदाहरणानि दृष्टानि तत्रापि विकल्पः एव द्रष्टव्यः। अन्तोदात्तताभावे बहुव्रीहौ प्रकृत्या पूर्वपदमिति पूर्वपदप्रकृतिस्वरः तत्र द्रष्टव्यः। तत्तत्पूर्वपदस्य प्रकृतिशिष्टस्वरं विज्ञाय। अस्तु। गौरसक्थ इति अस्ति अग्रिमम्। इति अत्र उदाहरणं भवति। गौरं सक्थि यस्य अथवा गौरे सक्थिनी यस्य इति वा बहुव्रीहि इति वा अत्र विग्रहः कर्तव्यः। बहुव्रीहौ सक्थक्षणोः स्वाङ्गात् शच् इत्यतः समासान्तः शच् इति प्रत्ययः अनुवर्तते। क्षन्तव्यः। समासान्तः शच् इति प्रत्ययः प्रकृते भवति। सा प्रक्रिया पूर्वं सर्वापि अस्माभिः पठिता वर्तते एव। अतः सक्थ इत्येतस्य अन्तोदात्तता भवति। ततः पूर्वपदप्रकृतिस्वरश्च अत्र भवति। अग्रे कथयति शुक्रगौरयोरादिः इति गौरस्याद्यन्तौ उदात्तौ इति गौरस्य गौर इति शब्दस्य आद्यन्तौ उदात्तौ भवतः। तेनात्र त्रैस्वर्यं फिटसूत्रमिति इति भाति। पूर्वं पठितम् अथवा स्मर्तव्यं सम्यक्तया। किं कथयति? तेनत्र त्रैस्वर्यं। तर्हि नाम गौरस्य आद्यन्तौ उदात्तौ नाम तर्हि द्वौ अत्र उदात्तौ भवतः। ततः नाम यस्मिन् पक्षे अन्तोदात्तता न भवति तस्मिन् पक्षे इदमुच्यमानं वर्तते। तर्हि गकारात् परतः औकारः रेफात् परतः च अकारः एतदुभयमपि प्रकृतसूत्रेण शुक्रगौरयोरादिः उदात्ततां भजते। ततः शेषनिघातः भवति। अतः त्रैस्वर्यम् अत्र भवति इति कथयति एषः। नाम त्रिविधाः स्वराः अत्र भवन्ति इति। द्वौ उदात्तौ ततः च उदात्तादनुदात्तः स्वरितः। तर्हि रेफात् परतः यः अकारः सः स्वरितः। तदनन्तरं स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः स्था इत्यत्र विद्यमानस्य अचः एकश्रुतिः भवति इति च अत्र अवगन्तव्यम्। सम्यक्। ततः अग्रिमम् उदाहरणमस्ति श्लक्षणसक्थः। श्लक्षणे सक्थिनी यस्य सः कथयति किं? कृत्यशुभ्यां स्नः श्लिषेरच्चोपधायाः इति श्लक्षणशब्दः अन्तोदात्तः। सम्यक्। इति आभ्यां सूत्राभ्याम् अन्तोदात्तता भवति। अतः नाम तदेव एषः विचारः पक्षे उच्यमानः वर्तते। यत्र तु अन्तोदात्तता वर्तते तत्र तु नाम सक्थ इति उत्तरपदान्तोदात्तता यत्र वर्तते तत्र तु तस्य सः एव तत्र थकारात् परतः उदात्तः अपि च तत्र शेषनिघातः अनुदात्तं पदमेकवर्जमित्यनेन भवति। परन्तु यस्मिन् पक्षे उत्तरपदान्तोदात्तता न भवति तत्र पूर्वपदप्रकृतिस्वरः भवति। तत्र श्लक्षणशब्दः अन्तोदात्तः भवति। णकारात् परतः यः अकारः सः उदात्तः तथैव तिष्ठति। ततः अनुदात्तं पदमेकवर्जमिति भवति। उदात्तादनुदात्तस्य स्वरितात् संहितायाम् अनुदात्तानाम् इति यथा यथं स्वरितत्वं यथा श्रुतित्वं च जायते। अग्रे कथयति
आक्रान्तात् किम् इत्यस्ति। आक्रान्तात् इति वस्तुतः अक्रान्तादेव अत्र वर्तते पाठः। अन्यत्रापि पाठः यदि अवलोक्येत, अतः भवतां पुस्तकेषु यदि आक्रान्तात् इति अस्ति तर्हि सः पाठः अयुक्तः एव इति मन्तव्यम्। आम्, तर्हि कथयति अक्रान्तात् किं चक्रसक्तः, चक्रे इव सक्थिनी यस्य सः चक्रसक्तः। अत्र क्र इति शब्दात् परतः सक्थ इति शब्दः वर्तते इति कृत्वा अन्तोपदात्त उत्तरपदान्तोदात्तता अत्र न भवति, अपि तु पूर्वपदप्रकृतिस्वरः एव भवति इति भावः। समीचीनम्। व्याख्याता मूलं प्रति अङ्गितं करोति। शचश्चित्वादिति मूले द्रष्टव्यम्। समासान्तस्य शचः चित्वात् नित्यमेव अन्तोदात्तत्वं भवति इति कथयति। चितः इत्यनेन व्याख्याता कथयति एतेन चित्स्वरस्यापवादः प्राप्तविभाषेयम् इति दर्शयति। प्राप्तविभाषेयं दर्शयति किं परादिच्छन्दसि, तत्र तु अग्रिमं सूत्रं खलु आरब्धं भवति। अतः समासान्तस्य शचः चित्वात् नित्यम् एव अन्तोदात्तत्वं भवति इति यदुक्तवान् तस्य व्याख्यात्रा एतावदेव उक्तं। किं नाम तत्र एतेन चित्स्वरापवादः, पाठभेदः ईषदत्र द्रष्टव्यः। दर्शयति इत्येतदनन्तरं प्रकृते पूर्णविरामः स्थापनीयः वस्तुतः। अन्यथा व्याख्यायाम् अनन्तरं या पङ्क्तिः वर्तते तया पङ्क्त्या सह सम्बन्धः अस्ति इति भ्रमः जायते। किम् उक्तवान् पुनः पश्यामः अधुना। एतेन चित्स्वरस्यापवादः प्राप्तविभाषेयमिति दर्शयति, नाम एषा प्राप्तविभाषा भवति इति भावः। नाम प्रकृते विभाषा इत्यस्य सम्बन्धः नास्ति इति कथयन् अस्ति एषः। चिदाश्रितः स्वरः तु नित्यस्वरः एव खलु। समासान्तस्य शचः चित्वात् नित्यमेव अन्तोदात्तत्वं भवति। नाम शचः चित्वमाश्रित्य प्रकृते नित्यम् अन्तोदात्तत्वं भवति, तर्हि प्रकृतसूत्रेण नित्यम् अन्तोदात्तता प्रकृते विहिता इति नार्थः। सः अर्थः अत्र नास्ति। नाम चितः इत्यनेन चिदन्तत्वात् प्रकृते नित्या अन्तोदात्तता या प्राप्ता सात्र विकल्प्यते सक्थञ्चाक्रान्तात् इत्यनेन। अतः प्राप्तविभाषा एषा तच्च स्पष्टीकरणं व्याख्यात्रा कृतं। प्राप्तविभाषेयमिति दर्शयति। एतदर्थं तद्वचनं मूले उक्तवान् इति भावः। अन्यथा एतां पङ्क्तिं दृष्ट्वा भ्रमः भवति। ओहो, तर्हि गतसूत्रात् विभाषा इति अत्र स्वीकर्तव्यं वा, तर्हि चितः इत्यनेनैव नित्यतया भवति वा, तथा चेत् प्रकृतसूत्रस्य प्रयोजनं किम् इत्यपि प्रश्नः उत्तिष्ठति। परन्तु तथा न, एषा प्राप्तविभाषा वर्तते इति पङ्क्तेः अथवा ग्रन्थकारस्य अभिप्रायः अत्र भवति इति भावः। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयं समासस्वरप्रकरणस्य अन्तिमं सूत्रं पठामः। अन्तिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। परादिच्छन्दसि मूलं पश्यामश्चेत् सूत्रं भवति परादिच्छन्दसि बहुलम् इति भवति सूत्रम्। अत्र परादिः इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। छन्दसि इति सप्तमीविभक्तेः एकवचनान्तं भवति। बहुलम् इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। परस्य आदिः परादिः, एवमत्र षष्ठीविभक्तेः षष्ठीसमासः अत्र अवगन्तव्यः। सक्थञ्चाक्रान्तात् इत्यतः सक्थमित्यनुवर्तते। उत्तरपदादिः इत्यतः उत्तरपदस्य इति अनुवर्तते। किञ्च तत्र अन्तः इति अधिकारस्तु अस्ति एव।
क्षन्तव्यः आदिग्रहणसामर्थ्यात् तस्य अत्र सम्बन्धो न भवति। आदिरुदात्तः इत्यतः उदात्तः इति तु अनुवर्तते एव। तत्र व्याख्याता कथयति परशब्देनात्र सक्थशब्द एव एवं खलु। गतसूत्रे यः सक्थे इति शब्दः पठितः सः शब्दः एव अत्र गृह्यते। तस्यैव पूर्वसूत्रे सन्निहितत्वात् तदाह परस्य सक्थशब्दस्य इति सूत्रार्थः द्रष्टव्यः मूले। छन्दसि परस्य सक्थशब्दस्य आद्युदात्तो वा अत्र विकल्पेन आद्युदात्तता भवति इति। सम्यक् इति। तर्हि अत्र आदौ उदाहरणं पश्यामः। तत्र अजिसक्थमा लभेत इत्यस्ति। अजिसक्थ इति शब्दे विचारः। अत्र किमुक्तं छन्दसि परस्य सक्थशब्दस्य आदुदात्तः। सक्थ इत्यत्र सकारात् परतः यः अकारः सः उदात्ततां प्राप्नोति एकस्मिन् पक्षे। ततः अनुदात्तं पदमेकवर्जमित्यनेन शेषनिघातः उदात्तात् अनुदात्तस्य स्वरितः इति क्थ इत्यत्र विद्यमानः थकारात् परतः अकारः स्वरितः च भवति विकल्पेन खलु। अतः पक्षे तु तत्र उत्तरपदान्तोदात्ततैव भवति अनुदात्तं पदमेकवर्जम् इति शेषनिघातश्च। सम्यक्। अत्र कश्चन विषयः इदानीमग्रे उच्यमानः वर्तते। वार्तिकं पठिष्यते। तद्वार्तिकं प्रवेशयन् ततः पूर्वं तद्वार्तिकार्थम् अपेक्षिताम् अवतरणिकां ब्रूते व्याख्याता। तां पठामः। ननु तर्हि परग्रहणमनर्थकं प्रकृतः हि सक्थशब्दः अनुवर्तते एवं खलु। परग्रहणं किमर्थं कर्तव्यं? सक्थशब्दः अत्र अनुवृत्त्या स्वीक्रियताम् एवं खलु। आदिश्छन्दसि बहुलम् इति वा किमपि सूच्यताम् एवं खलु। प्रकृतः हि सक्थशब्दः अनुवर्तते। नैतदस्ति बहुव्रीहेः अपि प्रकृतत्वात् तस्याद्युदात्तत्वं शङ्क्येत इत्यस्ति। बहुव्रीहि इत्यपि अत्र प्रकृतं भवति। तस्मात् तस्य आद्युदात्तत्वस्य अत्र शङ्का स्यात्। कथयति विभाषोत्पुच्छे इत्यतः विभाषा इति वर्तमाने बहुलग्रहणं प्रकृते बहुलग्रहणं कृतमस्ति खलु। बहुलग्रहणं बह्वर्थप्रदर्शनार्थम् इत्यस्ति। नाम तत्र एतावता तत्र परग्रहणस्य प्रयोजनम् उक्त्वा तदनन्तरम् इदानीं बहुलग्रहणं कुतः अपेक्षितम् इति कथयति विभाषोत्पुच्छे इत्यतः विभाषेति वर्तमाने बहुलग्रहणं बह्वर्थप्रदर्शनार्थं। नाम तत्र बहुलार्थः अस्माभिः ज्ञायते एव। बहुलग्रहणस्य अर्थः श्लोकेन दर्शयति। नाम कः अर्थः अत्र लभ्यते सः श्लोकेन अत्र उच्यमानः वर्तते। नाम श्लोकवार्तिकमिदं वर्तते इति भावः। कः अस्ति श्लोकः? तत्र इङ्गितं करोति परादिश्चेति। मूले पठनीयं किम्? परादिश्च परान्तश्च पूर्वान्तश्च विदृश्यते पूर्वादयश्च दृश्यन्ते व्यत्ययो बहुलं ततः इति श्लोकवार्तिकम्। कः अस्य श्लोकवार्तिकस्य अर्थः? तत्र विचारः कर्तव्यः। नाम सूत्रेण तु उक्तं परादिश्छन्दसि बहुलमिति। तर्हि अत्र किं? नाम परादिश्च परान्तश्च। नाम क्वचित् परस्य आदेः अपि दृश्यते उदात्तता। परान्तश्च परान्तस्य परस्य अन्तस्य अपि दृश्यते उदात्तता। पूर्वान्तश्चापि दृश्यते एवं खलु। कदाचित् तत्र पूर्वस्य अन्तस्यापि उदात्तता दृश्यते। पूर्वादयश्च दृश्यन्ते। अपि च पूर्वादिशब्देष्वपि प्रकृते उदात्तता दृश्यते व्यत्ययेन बहुलं ततः। एषा च व्यवस्था व्यत्ययेन अत्र द्रष्टव्या। व्यत्ययार्थः प्रकृते बहुलग्रहणसामर्थ्यात् लभ्यते इति कृत्वा एतावन्तः अर्थाः अत्र लभ्यन्ते इति भावः। तत्र अपि च नाम
सक्तशब्दः एव परतः अपेक्षितः इति नास्ति। अन्योपि शब्दः कश्चन परतः भवितुम् अर्हति। तस्य अन्यस्यापि कस्यचित् शब्दस्य अन्तोदात्तता वा पूर्वोदात्तता वा अन्यस्मिन् कस्मिंश्चित् शब्दे परतः पूर्वपदत्वेन विद्यमानः अन्यः कश्चन शब्दः तत्र अन्तोदात्तता वा पूर्वोदात्तता वा किञ्च बहुव्रीहिरेव अपेक्षितः इत्यपि नास्ति। समासान्तरे अपि पूर्वोत्तरपदयोः अन्तोदात्तता वा पूर्वोदात्तता वा इत्येवं रीत्या प्रकृते बहुलग्रहणात् अर्थः लभ्यते। सर्वोऽपि उपायः तत्र प्रयोगाणाम् अन्वाख्यानार्थं खलु अयम्। अतः यद्यपि नायं नूतनः विषयः अत्र प्रकरणान्ते बहुलग्रहणसामर्थ्यात् बहुविधान् उपायान् वयं तत्र कुर्मः एव खलु। किञ्च अत एव च उच्यते क्वचिदन्यदेव क्वचित् तत्र अन्यदेव भवति इति च एवं किल। उदाहरणानि पश्यामः। परादिः तु विजाता उरुक्षया इति भिन्नम् उदाहरणद्वयम् इति चिन्तयामि। अथवा एकमेव वाक्यं वा इति। आम्, एकमेव उदाहरणमस्ति। तु विजाता उरुक्षया इति तत्र कथयति व्याख्याता। उरूणां क्षयः निवासः इति विग्रहः। क्षयो निवासे इति क्षयशब्दः आद्युदात्तः पूर्वं पठितं खलु। एवं खलु कथयति समासस्येति अन्तोदात्तं बाधित्वा कृदुत्तरपदप्रकृतिस्वरेण उत्तरपदाद्युदात्तत्वं प्राप्तं तत्थाथादिस्वरेण बाधितम् अतः बाहुलकेन उत्तरपदाद्युदात्तत्वं प्रकृते। तर्हि उरु इति पूर्वपदं, क्षया इति उत्तरपदं, तत्र पूर्वः यः वर्तते क्ष इत्यत्र विद्यमानः अकारः सः उदात्तः भवति। ततः शेषनिघातः अनुदात्तं पदमेकवर्जं, ततः च उदात्तादनुदात्तस्य स्वरितः इति स्वरितविधानम्। कथयति एतच्च क्षीनिवासगत्योः इति धातोः बाहुलकादधिकरणे एरचिति माधवेन उक्तम्। तर्हि भाष्यादिषु नास्ति इति भावः। माधवस्य विचारः अत्र स्वीकृतः वर्तते इति व्याख्याता कथयति। वस्तुतस्तु घप्रत्ययान्तः नैव नाम क्षयशब्दस्य तत्र प्रत्ययविचारः अयम् उच्यमानः वर्तते। एरजन्तो वा घान्तो वा इति एवं खलु। तत्र माधवेन यः विचारः उक्तः सः विचारः आदौ उपस्थापितः। ततः कथयति वस्तुतस्तु घप्रत्ययान्तः क्षयशब्दः इति हरदत्तोक्तरीत्या थाथादिस्वरस्य, थाथादिस्वरः नाम थाथ घञ्ताजवित्रकाणाम् इति पूर्वं पठितं खलु। थाथादिस्वरस्य इह अप्राप्त्य कृदुत्तरपदप्रकृतिस्वरेणैव सिद्धम् इति पक्षान्तरम् अथवा व्याख्यानान्तरं शेखरे एतत् सर्वम् अस्ति। ततः एव उन्नीतं वर्तते सुबोधिनीकारेण, न केवलमत्र परन्तु अन्यत्र तत्रापि अस्माभिः दृष्टमेव आरम्भे। बालमनोरमायामपि तथैव आसीत्। बहु नाम अग्रे कथयति परादिश्च इत्यस्योदाहरणं तु, परादिश्छन्दसि इत्येतस्मिन् विषये कथयति वा, इत्यस्य उदाहरणं तु चोदयित्री सूनृतानाम् इति बोध्यम्। ऊनपरिहाणे एवं खलु। चुरादिष्वदन्तः णिच् क्विप् सुतराम् ऊनयति सुतराम् ऊनयत्यप्रियं। नाम कस्य शब्दस्य एषा व्युत्पत्तिः उच्यमाना वर्तते? सूनृतानाम् इत्येतस्य। पश्यामः। सुतराम् ऊनयति अप्रियमिति सून् तद्ऋतञ्च। सून् शब्दः पश्यन्तु, सून् शब्दः साधितः वर्तते। किं व्याख्यात्रा यः विचारः आरब्धः नाम परादिश्च इत्यस्य यदुदाहरणं सम्भवति तद् एवं रीत्या सम्यक्। तत्र सून् शब्दः साधितः, तस्य तत्र सूनृतानाम् इत्यत्र सून् इत्यस्य शब्दस्य व्युत्पत्तिः उक्ता। ततः कर्मधारयः उच्यमानः वर्तते सून् तद्धृतञ्च। सूञ्च तद्धृतञ्च सूनृतं, तस्य बहुवचने एतद् भवति। किं सूनृतानाम् एवं खलु। अयस्मयादीनि छन्दसि भक्त्वान् नलोपो न इति। नाम सून् इत्यत्र यः नकारः वर्तते तस्य नलोपः प्रातिपदिकान्तस्य इत्यनेन प्राप्तः यः नलोपः सः न भवति इति भावः। सम्यक्।
अतः वस्तुतः परादिः इति यदुक्तं क्व अत्र वार्तिके न तु सूत्रविषये इदमुच्यमानं वर्तते, नाम श्लोकवार्तिके परादिश्च परान्तश्च इत्येतत् परादिः इत्येतस्य वस्तुतः इदमुदाहरणं बोध्यम्। अन्यत्र विवादः लक्षितः खलु, क्व उरुक्षया इत्यत्र। यतः घप्रत्ययान्ततया तु तत्र कृदुत्तरप्रकृतिस्वरेणैव अन्तोदात्तता सिद्धा भवति, तत्र आद्युदात्तता सिद्धा भवति खलु, उत्तरपदाद्युदात्तता सिद्धा भवति खलु। अतः इदमत्र उदाहरणं बोध्यम् इति भावः। तदिदं सर्वमपि शेखरे विचारः, सर्वोऽपि विचारः शेखरे अस्ति, तत्रापि द्रष्टुं शक्नुमः। सम्यक्। अग्रे कथयति किं, परान्तः नाम परादेः उदाहृतं तु विजाता उरुक्षया, इदानीं परान्तः नियेन मुष्टिहत्यया कथयति। अत्र विचारः क्व अस्ति, मुष्टिहत्या इति तृतीया विभक्तेः एकवचनं खलु, मुष्टिहत्यया तत्र विचारः अस्ति। मुष्ट्या हननं मुष्टिहत्या, हनस्तच इति सुबन्ते उपपदे क्यपु, नाम मुष्टि इति सुबन्ते उपपदे सति हन् धातोः प्रकृते क्यपु इति प्रत्ययः भवति। ततः न लोपः, तुगादिकं सर्वं भवति, हत्या अदन्तलक्षणे टापि सति हत्या इति सिद्ध्यति, नाम उपपदे सत्येव सिद्ध्यति। स्वतन्त्रः हत्या इति प्रयोगः तु असाधुः। तदिदञ्च सर्वं कृतप्रकरणे अस्माभिः विस्तरेण पठितमेव किल। अग्रे कथयति, कृदुत्तरपदप्रकृतिस्वरोऽत्र प्राप्तः, तथा चेत् तदेव उत्तरपदाद्युदात्तता स्यात्, परन्तु प्रकृते परस्य अन्तः नाम हत्या इत्यत्र विद्यमानः अन्त्यः यः शब्दः तस्य एव उदात्तता भवति इति भावः। ततः अनुदात्तं पदमेकवर्जम् इति स्वरितासंहिता उदात्तादनुदात्तस्य स्वरितः इत्यादि विधानञ्च यथा यथम् अत्रापि अवगन्तव्यम्। सम्यक्। यस्त्रिचक्रकः कथयति, बहुव्रीहित्वात् पूर्वपदप्रकृतिस्वरः प्राप्तः, परन्तु प्रकृते अपि प्रकृते बहुलग्रहणसामर्थ्यात् तत्रापि उत्तरपदान्तोदात्ततैव भवति। ततः तत्र अनुदात्तं पदमेकवर्जम् इति, अपि च तदेव शेषनिघातादिकं यथा यथं भवति इति भावः। ततः पूर्वान्तः, अग्रे तत्र कथयति मूले पूर्वान्तः, तत्र पूर्वान्तस्य उदाहरणं विश्वायुर्धेः, विश्वायुः इति भवति। तत्र विश्वम् आयुः यस्मिन् इति बहुव्रीहिः, विश्वशब्दः कन्प्रत्ययान्तः पूर्वपदप्रकृतिस्वरेण आद्युदात्तः, एवं खलु, नित्यादिर्नित्यम् आद्युदात्तः प्राप्तः यदनन्तरं पूर्णविरामः, परन्तु तदेव बहुलग्रहणसामर्थ्यात् पूर्वान्तः इति यः अर्थः लब्धः, तत्र विश्वायुर्धेः इत्यत्र पूर्वस्य विश्व इत्येतस्य अन्तोदात्तता भवति, पूर्वस्य अन्तोदात्तता भवति। ततः यथा यथम् अनुदात्तं पदमेकवर्जमिति शेषनिघातादिकम् अत्र प्रवर्तते इति भावः। इति एवं बहुलग्रहणसामर्थ्यात् एतावान् अयम् अर्थः अत्र लब्धः भवति इति। अग्रे कथयति, इति सुबोधिन्यां समासस्वरप्रकरणम् इति। मूले च कथयति, इति समासस्वराः। एवञ्च समासस्वरप्रकरणमत्र उपसंहृतं भवति। प्रकरणस्यास्य अन्तिमः च अयं पाठः अपि अत्र सम्पन्नः भवति। स्वरप्रकरणसम्बद्धम् अग्रिमं प्रकरणम् आदाय, तिङन्तस्वराः इत्याख्यं प्रकरणमादाय अग्रिमे पाठे वयम् उपस्थिताः भविष्यामः। मङ्गलं कुर्वन्तः एतं पाठमत्रैव उपसंहरेम। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ती च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुय्यमानोऽप्यगुणो विभुर्विजयते तराम्। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। एवञ्च समासस्वरप्रकरणस्यास्य अन्तिमः 7 एषः पाठः सम्पन्नतां गतः।